प्रभवाय साक्षी गुरुवर्याय नमो नमः पद्मश्री गुरुभ्यो नमः तदेव लग्नम् दिनम् तदेव ताराबलम् चन्द्रबलम् तदेव ्रीरामं भूयो भूयो नमाम्यहम् अपग्रामं तु भूतानि पिशाचाः प्रेतपुष्यकान्दादिनं योगासनाय विमलासनं कूर्मासनाय इदं ब्रह्मगुणे महे यागशाला मण्डपे अस्मिन् वर्तमानव्यावहारिक चान्द्रमानेन प्रभवान् सस्य संवत्सराणां मध्य विरोधे नाम संवत्सरेरुत्तरायणे ऋतौ माघमासे शुक्लपक्षे द्वितीयायां भानुवासरयुक्तायां श्रवणानक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण शुभमुहूर्त एवं गुणविशेषणविशिष्टायामस्यां शुभदिनौ अस्य देवदेवस्य श्रीमदकटाण्डकोटिब्रह्माण्डनायकस्य श्रीपदे पुरुषोत्तमस्य आदिमध्यान्तर्रहितस्य श्रीक्षेपदेवाराधनाख्ये कर्मणि तत्पूर्वे वस्तुशुत्यर्थं स्थलशुत्यर्थं मण्डपशुत्यर्थं यागजालार्थं
Yeah.